नमः सर्वेभ्यः। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गतसप्ताहे वयं किं पठितवन्तः? उपेन्द्रवज्र इन्द्रवज्र इति विषये पठितवन्तः। इदानीं उपजातिः इति विषये पश्यामः। किन्तु तस्मात् पूर्वं वयं गतसप्ताहे पठितवन्तः किल, उपेन्द्रवज्र इन्द्रवज्र। तस्मिन् विषये एकवारं पुनरावर्तनं कृत्वा वयम् अग्रे सरेम। एकनिमिषम्। आदौ छन्दः इत्युक्ते किम्? छन्दः इत्युक्ते वेदः, पद्यम्, इच्छा इति बहवः अर्थाः सन्ति। अत्र छन्दः अपि वैदिकछन्दः, लौकिकछन्दः इति अस्ति। वैदिकछन्दः इत्युक्ते तत्र कति अक्षराणि भवन्ति इति विषये एव प्राधान्यम् अस्ति। उदाहरणार्थं वयं गायत्रीमन्त्रं स्वीकुर्मः चेत् गायत्रीमन्त्रस्य छन्दः गायत्री, अतः एव गायत्री इति नाम। तत्र पादाः त्रयः पादाः एव भवन्ति। अक्षराणि 24 अक्षराणि भवन्ति। लौकिकछन्दसि अपि गायत्री छन्दः अस्ति, किन्तु तत्र पादाः त्रयः न 4 पादाः भवन्ति। अतः प्रत्येकस्मिन् पादे 6 अक्षराणि भवन्ति। लौकिकछन्दसि केचन नियमाः सन्ति। कति पादाः भवितव्यं, तदनन्तरं कति अक्षराणि भवितव्यं, कुत्र गुरु अक्षरं भवितव्यं, कुत्र लघु अक्षरं भवितव्यम्, एतादृशं तत्र अक्षराणां विन्यासरीतिः अस्ति लौकिकछन्दसि। किन्तु वैदिकछन्दसि तादृशं न। तत्र गुरु कुत्र भवितव्यं, लघु कुत्र भवितव्यम्, एतादृशं किमपि तत्र नियमः नास्ति। तत्र एव भेदः। अतः वैदिकछन्दसि अक्षराणां विन्यासरीतिविषये किमपि नियमः इति नास्ति। लौकिकछन्दसि नियमाः सन्ति। पिङ्गळाचार्यः केचन नियमाः निर्मितवान्। अतः लौकिकछन्दसि केवलं 4 पादाः भवन्ति। 4 पादाः भवति चेत् तस्य किमपि नाम अस्ति, पद्यम् इति। पद्यम् इत्युक्ते तत्र 4 पादाः सन्ति इति अस्माभिः अवगन्तव्यम्। तत्र पद्यं काव्येषु अधिकतया दृश्यते। अभिज्ञानशाकुन्तलं, मेघदूतं, कुमारसम्भवम् एतादृशम् अधिकतया काव्येषु दृश्यते। तदनन्तरम् इतिहासे अपि रामायणे अपि अस्ति,
महाभारते अपि अस्ति, भगवद्गीतायामपि अस्ति। अतः पद्यम् इत्युक्ते चत्वारः पादाः भवन्ति। अतः लौकिकछन्दसि सर्वेषु अपि वयं पश्यामः चेत् चत्वारः पादाः एव भवन्ति। छन्दसः वृत्तम् इत्यपि अन्यत् नाम अस्ति। वृत्तम् इत्युक्ते लौकिकछन्दः इति अस्माभिः स्मर्तव्यम्। अतः वृत्तम् इत्युक्ते लौकिकछन्दः एव। वयम् इदानीम् उदाहरणं पश्यामः। एकनिमिषम्। अत्र उदाहरणम् अस्ति। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। भगवद्गीतायाम् एतत् पद्यमस्ति। किमर्थं पद्यम्? तत्र चत्वारः पादाः सन्ति, अतः पद्यम् एव। तत्र प्रत्येकस्मिन् पादे 8 अक्षराणि भवन्ति, अतः अनुष्टुप् छन्दः। प्रत्येकस्मिन् पादे कति अक्षराणि भवति इत्यपि अस्माभिः द्रष्टव्यम्। अत्र गायत्री छन्दसि इत्युक्ते 24 अक्षराणि भवन्ति। प्रत्येकस्मिन् पादे 6 अक्षराणि भवन्ति। उष्णिक् इत्युक्ते 27 अक्षराणि, 28 अक्षराणि भवन्ति। प्रत्येकस्मिन् पादे 7 अक्षराणि भवन्ति। तादृशमेव अन्येषु छन्दस्सु अपि। अनुष्टुप् छन्दः इति वयं कथं ज्ञातुं शक्नुमः? तत्र प्रत्येकस्मिन् पादे कति अक्षराणि सन्ति इति अस्माभिः गणनं कर्तव्यम्। अत्र 8 अक्षराणि सन्ति। 1 2 3 4 5 6 7 8 इति। तादृशमेव अन्येषु पादेषु अपि। अतः अनुष्टुप् छन्दः एव तत्र अस्ति। एतस्मिन् पद्ये 4 पादाः अपि सन्ति। तत्र प्रत्येकस्मिन् पादे 8 अक्षराणि सन्ति इति कारणेन अनुष्टुप् छन्दः। अक्षराणां विन्यासरीतिः इत्युक्ते कुत्र लघु अक्षरम् अस्ति, कुत्र गुरु अक्षरम् अस्ति, तादृशं नियमः अपि सन्ति। गणः अस्ति किल, तत्र गणः इत्युक्ते किं भवति? 3 अक्षराणि भवन्ति प्रत्येकस्मिन् गणे। या गण इति अस्ति, रा गण इति अस्ति, ता गण इति अस्ति। गतसप्ताहे वयं तत् सर्वं दृष्टवन्तः। अतः तत्र विन्यासरीतिः इत्युक्ते अरेञ्ज्मेण्ट् आफ् द लेटर्स् इन् अ पर्टिक्युलर् मैनर्। अक्षराणां विन्यासरीतिः इत्युक्ते अरेञ्ज्मेण्ट् आफ् लेटर्स् इन् अ पर्टिक्युलर् मैनर् इति अर्थः। अतः या गण वयं स्वीकुर्मः चेत् तत्र 3 अक्षराणि भवन्ति। तदनन्तरं तत्र प्रथम अक्षरं लघु भवति, द्वितीय अक्षरं तृतीय अक्षरं गुरु भवति। तादृशं रागण वयं पश्यामः चेत् मध्ये लघु अक्षरं भवति, पूर्वमपि गुरु अक्षरमेव, अनन्तरमपि गुरु अक्षरमेव तत्र भवति। तादृशं विन्यासरीतिः इत्युक्ते गणः कस्य गणे अस्ति, या गणः वा, रा गणः वा, ता गणः वा, तादृशम् अत्र गणः अस्ति, गणाः सन्ति।
तदनन्तरं यतिः यतिः इत्युक्ते किं विरामः इति अर्थः विश्रामस्थानं विरामः इत्युक्ते विश्रामस्थानं रेस्टिंग प्लेस अ शॉर्ट पास कुत्र भवति यतिः सामान्यतया विरामः पादस्य अन्ते एव भवति किन्तु दीर्घवृत्तानि सन्ति चेत् तर्हि यदि दीर्घवृत्तानि सन्ति तर्हि तेषु वृत्तेषु विरामः पादमध्ये अपि भवति वयं गतसप्ताहे एव उदाहरणं दृष्टवन्तः भुजङ्गप्रयातम् इत्यपि दृष्टवन्तः तदनन्तरं पञ्चचामरं शार्दूलविक्रीडितम् अत्र शार्दूलविक्रीडितं रामो राजमणि सदा विजयते इति श्लोकं वयं इति पद्यं वयं दृष्टवन्तः तत्र किम् अभवत् तत्र कति अक्षराणि भवन्ति प्रत्येकस्मिन् पादे 19 अक्षराणि भवन्ति तत्र यतिः कुत्र भवति 12 अक्षराणात् अनन्तरं भवति तदनन्तरं पादस्य अन्ते अपि भवति तत्र यतिः मध्ये एव भवति प्रत्येकस्मिन् पादे 19 अक्षराणि भवन्ति किन्तु पादस्य अन्ते न भवति तत्र आदौ 12 अक्षराणाम् अनन्तरं यतिः भवति द्वितीय यतिः पादस्य अन्ते भवति तादृशं पादस्य मध्ये अपि भवति यतिः कदा भवति तादृशं यदा बहूनि अक्षराणि सन्ति चेत् 19 अक्षराणि 20 अक्षराणि 40 अक्षराणि एतादृशं बहूनि अक्षराणि सन्ति चेत् तत्र पादस्य मध्ये अपि यतिः भवति तदनन्तरं पादस्य अन्ते अपि यतिः भवति इन्द्रवज्रा उपेन्द्रवज्रा इति वृत्तस्य नाम तत्र त्रिष्टुप् इति तस्य जातिः वैदिकछन्दसि केवलं जातिनाम एव तत्र भवति किमर्थं चेत् तत्र अक्षराणां विन्यासरीतिः इति किमपि नास्ति इति कारणेन केवलं जातिनाम एव तत्र दृश्यते अनुष्टुप् त्रिष्टुप् जगति एतादृशं किन्तु लौकिकछन्दसि किं भवति तत्र अक्षराणां विन्यासरीतिः भवति इति कारणेन अक्षराणां विन्यासरीतिः इत्युक्ते कुत्र लघु भवति कुत्र गुरु अक्षरं भवति इति तत्र केचन क्रमेण एव अक्षराणां विन्यासः भवति तादृशं वयं पश्यामः चेत् त्रिष्टुप् इत्युक्ते किं त्रिष्टुप् इत्युक्ते तत्र 11 अक्षराणि भवन्ति प्रत्येकस्मिन् पादे 11 अक्षराणि भवन्ति इति वयं सर्वे जानीमः एव अत्र वैदिकछन्दसि अपि प्रत्येकस्मिन् पादे तत्र 11 अक्षराणि एव भवन्ति किन्तु तत्र अक्षराणां विन्यासरीतिः इति किमपि नास्ति अतः तत्र केवलं त्रिष्टुप् एव छन्दः इत्युक्ते तत्र केवलं एषः छन्दः त्रिष्टुप् छन्दः इत्येव वयं वक्तुं शक्नुमः किन्तु लौकिकछन्दसि वयं केवलं त्रिष्टुप् इति न वक्तुं शक्नुमः किमर्थम् इत्युक्ते अत्र इन्द्रवज्रायामपि उपेन्द्रवज्रायामपि उपजात्यामपि वयं पश्यामः चेत् प्रत्येकस्मिन् पादे 11 अक्षराणि भवन्ति किन्तु इन्द्रवज्रायां प्रथमम् अक्षरं गुरुः भवति अतः तत्र प्रथमः गणः ता-गणः इति भवति उपेन्द्रवज्रायां प्रथमः वर्णः लघुः प्रथमः वर्णः इत्युक्ते प्रथमम् अक्षरं लघु भवति
तदनन्तरं प्रथमः गणः ज-गणः भवति। तत्र एव भेदः। अत्र इन्द्रवज्रायां त त ज ग ग अक्षराणां विन्यासरीतिः अस्ति इति कारणेन आदौ गणः भवति। अत्र ता गण इत्युक्ते किं? गुरु गुरु लघु। अत्र ता गणद्वयं भवति इन्द्रवज्रायां, तदनन्तरं ज गणः भवति। ज गणे गुरुः मध्ये भवति, लघु अक्षरं आदौ भवति, तदनन्तरम् अन्ते अपि भवति। गुरुद्वयम् अस्ति। किन्तु उपेन्द्रवज्रायां किम् अस्ति? ज-गणः भवति। अन्ये सर्वे यथा इन्द्रवज्रायां गणाः सन्ति तादृशमेव उपेन्द्रवज्रायामपि सन्ति। कुत्र भेदः? प्रथमगणः इन्द्रवज्रायां ता-गणः भवति, उपेन्द्रवज्रायां ज-गणः भवति। तत्रापि वयं ता-गणः ज-गणः पश्यामः चेत् ता-गणे अत्र गुरु गुरु लघु इति अस्ति, ज-गणे लघु गुरु लघु इति अस्ति। तत्रापि भेदः केवलं प्रथम अक्षरे एव। द्वितीयाक्षरं ता-गणे अपि गुरुः एव, ज-गणे अपि गुरुः एव। तृतीयाक्षरं ता-गणे अपि लघुः एव, ज-गणे अपि लघुः एव। कुत्र भेदः? केवलं प्रथम अक्षरं। प्रथम अक्षरं तत्र इन्द्रवज्रायां गुरुः अस्ति, उपेन्द्रवज्रायां लघुः अस्ति। तत्र एव भेदः। एकस्य अक्षरस्य कारणेन एव तत्र भेदः भवति। इन्द्रवज्रा उपेन्द्रवज्रा वृत्तस्य भेदः केवलम् एकस्य अक्षरस्य कारणेन एव। अतः त्रिष्टुप् इत्युक्ते जातिः, इत्युक्ते वृत्तानां समूहः एव जातिः। इन्द्रवज्रापि त्रिष्टुप् जातिः एव, उपेन्द्रवज्रापि त्रिष्टुप् जातिः एव, उपजातिः अपि त्रिष्टुप् जातिः एव। अत्र केवलं त्रिष्टुप् इत्युक्ते वयं जानीमः प्रत्येकस्मिन् पादे 11 अक्षराणि भवन्ति। किन्तु तत्र इन्द्रवज्रा अस्ति वा, उपेन्द्रवज्रा अस्ति वा, उपजातिः अस्ति वा इति के गणाः सन्ति इति दृष्ट्वा एव वयं वक्तुं शक्नुमः। तत्र एव भेदः भवति। अतः त्रिष्टुप् इत्युक्ते जातिः, वृत्तानां समूहः। इन्द्रवज्रा वृत्तम् एकं वृत्तम्, उपेन्द्रवज्रा एकं वृत्तम्, उपजातिः अपि एकं वृत्तं। ये सर्वे अपि वृत्तानि एव। येषां समूहः एव त्रिष्टुप् जातिः इति भवति। इदानीम् उपजातिः इत्युक्ते किम् इति पश्यामः। इन्द्रवज्रायाः उपेन्द्रवज्रायाः मिश्रणमेव उपजातिः। उदाहरणार्थं एतत् श्लोकं वाल्मीकिरामायणे अस्ति। श्लोकं न, एतत् पद्यं वाल्मीकिरामायणे अस्ति। नमोस्तु रामाय लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। एतत् श्लोकं हनुमान् वदति। कदा वदति? सः सीतायाः अन्वेषणं कर्तुं लङ्कां गच्छति। सर्वत्र सः पश्यति, किन्तु कुत्रापि सः न सीतादेवीं पश्यति। तस्मिन् समये सः प्रार्थना करोति। किं प्रार्थनां करोति? सः रामं प्रार्थनां करोति, लक्ष्मणमपि प्रार्थनां करोति, तदनन्तरं सीतामपि प्रार्थना करोति। तदनन्तरं पञ्चभूतानपि सः प्रार्थना करोति।
नमोस्तु अत्र प्रथम पद्ये किम् अस्ति? रामाय लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै इत्युक्ते सीतादेवी। तदनन्तरं रुद्र इन्द्र यमानि, तदनन्तरं चन्द्र अर्क मरुत् गणेभ्यः पञ्च रुद्रमपि सः, रुद्रम् इत्युक्ते ईश्वरमपि सः प्रार्थना करोति। तदनन्तरं इन्द्रदेवमपि प्रार्थना करोति। तदनन्तरं चन्द्रभगवान्, सूर्यभगवान्, मरुत् इत्युक्ते वायुभगवान्, सः सर्वं प्रार्थना करोति। किं करोति? सर्वान् प्रार्थना करोति। अहं सीतादेवीं न पश्यामि, कृपया मां साहाय्यं करोतु तस्याः अन्वेषणार्थम् इति। तदनन्तरमेव हनुमान् सीतादेवीं अशोकवने पश्यति। तस्मात् पूर्वं सः एतत् श्लोकं वदति। अतः वयमपि किमपि कार्यम् आरम्भं कुर्मः चेत् तस्मात् पूर्वम् एतत् श्लोकं वदामः चेत् तस्य कार्यस्य सिद्धिः सम्यक् रीत्या भवति इति काञ्ची महापेरियवा सः एकवारम् उक्तवान्। It's a very powerful shloka because it is this shloka, after telling the shloka only Hanumanji was able to find Sita Devi. He felt very dejected and he was sitting there. What to do? I don't know. How will I go and say Rama? I'm not able to find Sita Devi. Like that, he was very dejected. And when he sat, he recited this shloka. Once he finished reciting this shloka, he was able to find Sita Devi in Ashokavana. So it's a very, very powerful shloka. Astu. So etasya पद्यस्य वृत्तम् उपजातिः। अत्र पश्यामः चेत् अत्र 4 पादाः सन्ति, अतः पद्यमेव। प्रत्येकस्मिन् पादे के गणाः सन्ति? अक्षराणि आदौ वयं किं करणीयम्? एकं पद्यम् अस्ति चेत् तत्र 4 पादाः सन्ति वा इति द्रष्टव्यं। तदनन्तरं प्रत्येकस्मिन् पादे कति अक्षराणि सन्ति इति दृष्ट्वा पृथक् पृथक् करणीयम्। तदनन्तरं प्रत्येकस्य अक्षरस्य तत्र किम् अस्ति? गुरुः अस्ति वा, किं लघु अक्षरं वा, गुरु अक्षरं वा इत्यपि तत्र द्रष्टव्यम्। तदनन्तरं लघु गुरु लघु इति अस्ति वा, गुरु लघु गुरु इति अस्ति वा, गुरु गुरु लघु इति अस्ति वा, कीदृशः गणः तत्र अस्ति तदपि द्रष्टव्यम्। एतादृशं वयं पश्यामः चेत् तत्र प्रथमपादे, तृतीयपादे, चतुर्थपादे तत्र अक्षराणां विन्यासरीतिः समानम् अस्ति। आदौ लघु अस्ति, गुरु अस्ति, लघु अस्ति, गुरु गुरु लघु, लघु गुरु लघु, गुरु गुरु। तादृशमेव अन्येषु पादेषु, केवलं द्वितीयपादं त्यक्त्वा अन्येषु पादेषु तादृशमेव अक्षराणां विन्यासरीतिः अस्ति। अतः वयं 3 अक्षराणि पृथक् कुर्मः, 3 अक्षराणि स्वीकृत्य पृथक् कुर्मः चेत् आदौ लघु गुरु लघु, कः गणः? लघु गुरु लघु, ज गणः, अतः ज। गुरु गुरु लघु, तत् गुरु गुरु लघु इति अस्ति चेत् त गणः। पुनः गुरु लघु गुरु, अतः ज गणः एव। तदनन्तरं गुरुद्वयम् अस्ति। एतादृशम् अस्ति चेत् कस्य वृत्तस्य लक्षणम् एतत्? ज त ज ग घ इति
उपेन्द्रवज्रा इति वृत्तस्य लक्षणं जात ज ग ग। अतः प्रथमपादः अपि उपेन्द्रवज्रा एव, तृतीयपादः अपि उपेन्द्रवज्रा एव, चतुर्थपादः अपि उपेन्द्रवज्रा एव। द्वितीयपादे कीदृशः अक्षराणि विन्यासरीतिः अस्ति, तत्र कति गणाः सन्ति, के गणाः सन्ति इति पश्यामः चेत् आदौ गुरु गुरु लघु इति अस्ति। गुरु गुरु लघु तागणः, तदनन्तरं लघु गुरु गुरु लघु, पुनः गुरु गुरु लघुः एव, अतः पुनः तागणः एव भवति। तदनन्तरं लघु गुरु क्षम्यतां गुरु लघु गुरु क्षम्यतां लघु गुरु लघु, लघु गुरु लघु इति अस्ति चेत् तत्र जागणः लघु गुरु लघु, अतः तागणः तागणः जागणः, तदनन्तरं गुरुद्वयम् अस्ति। एतत् लक्षणं कस्य वृत्तस्य लक्षणम् इति पश्यामः चेत् इन्द्रवज्रायाः लक्षणम्। उपजातिः इत्युक्ते किं? तत्र इन्द्रवज्रा अपि भवति, उपेन्द्रवज्रा अपि भवति। तत्रापि तादृशमेव, उपेन्द्रवज्रा अस्ति प्रथमपादे, तृतीयपादे, चतुर्थपादे, इन्द्रवज्रा द्वितीयपादे अस्ति, तत्र मिश्रणम् अस्ति। अतः केषुचित् पादेषु उपेन्द्रवज्रा भवति, केषुचित् पादेषु इन्द्रवज्रा अपि भवति चेत् तत्र उपजातिः अस्ति। तत्र उपेन्द्रवज्रायाम् इन्द्रवज्रायां मिश्रणम् अस्ति इति कारणेन एतत् पद्यम् उपजातिः इति वृत्तस्य नाम। तत्र सर्वदा एतादृशमेव भवति वा? केवलं द्वितीयपादे इन्द्रवज्रा, अन्येषु पादेषु उपेन्द्रवज्रा इति भवति वा इति वयं पश्यामः चेत् न, सर्वदा एतादृशं न। एकमपि उदाहरणं वयं पश्यामः। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः, पूर्वापरौ तोयनिधि विगाह्य स्थितः पृथिव्या इव मानदण्डः। तत्र हिमालय इति पर्वतः अस्ति, वयं सर्वे जानीमः एव, तस्मिन् विषये एव एतत् पद्यम्। अत्र कस्मिन् दिशि हिमालयः अस्ति, तदनन्तरं हिमालयः एव मानदण्डः इति भवति, इत्युक्ते मेजर्मेण्ट् यार्ड्स्टिक्। हिमालयः becomes a measurement yardstick, क्षम्यताम्। हिमालयो नाम नगाधिराजः इत्युक्ते पर्वतेषु हिमालयः एव उन्नतः पर्वतः, अतः हिमालयः एव पर्वतानां राजः। पर्वतेषु राजः इत्युक्ते the supreme mountain, superior thing. So among the mountains, Himalaya, it's in northern direction. Asti uttarasyam dishi. Dishi ityukte direction. In which direction it is? It is in north. Purva parau toya nidhi. In the east and west, we have toya nidhi. Toya ityukte, it refers to the ocean, water. Toyam ityukte water, but here it refers to the ocean, samudraha. Nidhi ityukte treasure. Vigahya stitaha. So in between east and west ocean, having the ocean, both the ocean on the sides, on the east and west, Vigahya stitaha ityukte, like it is in between, it is there in between both the oceans. And Prithivya iva mana dandaha. It's like a Himalayas, which is in between the east and west side ocean, is like a measuring yardstick for the earth.
पृथिवी इत्युक्ते earth. So it's the earth's yardstick, measuring yardstick. Just a description about Himalaya. Okay. एतस्मिन् पद्ये वयं पश्यामः चेत् तत्रापि 4 पादाः सन्ति, अतः पद्यमेव. किन्तु तत्र किं वृत्तमस्ति? इन्द्रवज्रा अस्ति. किमर्थं वयं ज्ञातुं शक्नुमः? उपजातिः इत्युक्ते तत्र केवलम् इन्द्रवज्र उपेन्द्रवज्रायाः मिश्रमेव भवति. वयं सर्वे जानीमः, केवलं प्रथमगणं त्यक्त्वा अन्ये सर्वे गणाः समानं भवति इन्द्रवज्रायाम् उपेन्द्रवज्रायाम्. तत्रापि प्रथमगणे प्रथम अक्षरं त्यक्त्वा अन्ये सर्वाणि अक्षराणि समानमेव भवति इन्द्रवज्रायाम् उपेन्द्रवज्रायाम्. अतः केवलं वयं प्रथम अक्षरं दृष्ट्वा वयं ज्ञातुं शक्नुमः तत्र इन्द्रवज्रा अस्ति वा उपेन्द्रवज्रा वृत्तम् अस्ति वा इति. इन्द्रवज्रा इत्युक्ते तत्र किम् अस्ति? प्रथम अक्षरं तत्र इ अस्ति, तदनन्तरम् इन् इद्र इति अस्ति, अतः संयुक्त अक्षरम् अस्ति इति कारणेन इ गुरु अक्षरं भवति. तत्र पश्यतु कुत्र कुत्र गुरु अक्षरं भवति. प्रत्येकस्मिन् पादे प्रथम अक्षरं गुरु अक्षरं कुत्र कुत्र अस्ति इति पश्यामः चेत् तत्र अ प्रथमपादे प्रथम अक्षरम् अ गुरु अक्षरं. किमर्थम्? अ अनन्तरं संयुक्ताक्षरम् अस्ति, अतः गुरु अक्षरमेव अ. तत्र इन्द्रवज्रा. यथा इन्द्रवज्रा इति नामे प्रथम अक्षरं गुरु अक्षरं भवति, तादृशं तत् इन्द्रवज्रायस्य पादे अपि इन्द्रवज्रायाः पादे अपि प्रथम अक्षरं गुरुः एव, अतः गुरुः तत्र अस्ति. द्वितीयपादे गुरुः अस्ति वा प्रथम अक्षरं? न, हि इत्येव अस्ति. अतः इन्द्रवज्रा नास्ति चेत् किं भवितुम् अर्हति? तत्र उपेन्द्रवज्रा. उपेन्द्रवज्रा तत्रापि पश्यतु, उपेन्द्रवज्रा इति नामे प्रथम अक्षरं लघु अक्षरम्, अतः उपेन्द्रवज्रायां वृत्ते प्रथम अक्षरं लघु. यथा नामे प्रथमाक्षरं लघु भवति, तत्र पादे अपि प्रथमाक्षरम् उपेन्द्रवज्रा पादे अपि वृत्ते अपि प्रथमाक्षरं लघु एव भवति, अतः तत्र लघु अस्ति, अतः उपेन्द्रवज्रा. इन्द्रवज्रा इत्युक्ते प्रथमाक्षरं गुरु एव, तत्र पू इति गुरु एव, गुरु अक्षरमेव, अतः इन्द्रवज्रा. तत्र स्थि इति अस्ति. स्थि इति गुरु अक्षरं वा लघु अक्षरं वा? लघु एव, स्थि, अतः उपेन्द्रवज्रा. अतः केवलं प्रथम अक्षरं दृष्ट्वा एव वयं ज्ञातुं शक्नुमः तत्र इन्द्रवज्रा अस्ति वा उपेन्द्रवज्रा अस्ति वा इति. अतः उपजातिः इति किमपि पद्यम् अस्ति चेत् तत्र गत्वा पश्यन्तु, प्रत्येकस्मिन् पादे प्रथम अक्षरं किम् अक्षरं? लघु अक्षरं वा गुरु अक्षरं वा? लघु अक्षरम् अस्ति चेत् उपेन्द्रवज्रा, गुरु अक्षरम् अस्ति चेत् इन्द्रवज्रा. एतादृशं वयं निर्णयं कर्तुं शक्नुमः सुलभतया. एतस्मिन् उदाहरणे इन्द्रवज्रा प्रथमपादे अस्ति, तृतीयपादे अस्ति, द्वितीयपादे चतुर्थपादे उपेन्द्रवज्रा अस्ति. अतः एतादृशं मिश्रणमपि भवितुम् अर्हति उपजातिवृत्ते. पूर्व उदाहरणे तत्र 3 पादौ वयं दृष्टवन्तः किल? पूर्व उदाहरणे किम् आसीत्? उपेन्द्रवज्रा पादौ 3 पादौ आसीत्, प्रथमपादे तृतीयपादे चतुर्थपादे. इन्द्रवज्रा केवलं द्वितीयपादे एव अस्ति. किन्तु एतस्मिन् उदाहरणे इन्द्रवज्रा पादद्वये भवति, उपेन्द्रवज्रा पादद्वये भवति.
इन्द्रवज्र प्रथमपादे तृतीयपादे भवति, उपेन्द्रवज्र द्वितीयपादे चतुर्थपादे भवति। एतादृशं मिश्रणमपि भवति एव। नो चेत् उपेन्द्रवज्र प्रथमपादे तृतीयपादे, इन्द्रवज्र द्वितीयपादे चतुर्थपादे अपि भवितुम् अर्हति। नो चेत् अर्धभागः इत्युक्ते प्रथमपादे द्वितीयपादे इन्द्रवज्र, तृतीयपादे चतुर्थपादे उपेन्द्रवज्र, तादृशमपि भवितुम् अर्हति। अतः मिश्रणं किमपि तत्र भवितुम् अर्हति। केवलम् एकपादे इन्द्रवज्र, केवलम् उपेन्द्रवज्र एकपादे तादृशम् अपि भवितुम् अर्हति। अन्ये सर्वेषु पादेषु किमपि अन्यत् वृत्तम् अपि भवितुम् अर्हति। अन्यत् वृत्तम् इत्युक्ते अहं केवलम् इन्द्रवज्र उपेन्द्रवज्र विषये एव वदामि। अन्यत् वृत्तम् इत्युक्ते किमपि अन्यत् वृत्तं न अनुष्टुप् न भवितुम् अर्हति। तत्र अनुष्टुप् किमर्थं चेत् एतत् त्रिष्टुप् एव, इन्द्रवज्र उपेन्द्रवज्र। शालिनी इत्यपि त्रिष्टुप् एव। शालिनी इति एकं वृत्तम् अस्ति, तदपि त्रिष्टुप् एव। अतः उपजातिः इत्युक्ते तत्र केवलम् इन्द्रवज्र उपेन्द्रवज्र वृत्तमेव भवति। तत्रापि इन्द्रवज्र उपेन्द्रवज्र मिश्रणं बहवः सन्ति। It can be either just one Indravajra and the rest 3 be Upendravajra, or just one Upendravajra, the other 3 being Indravajra, or 2 Indravajras, 2 Upendravajras, and it can be in the first or the last part, or the second or the third part, something like that. So all kinds of combinations is possible there. So Upajatihi itukte, it can be any kind of mix between Indravajra and Upendravajra. अत्र अन्यानि उदाहरणानि अपि सन्ति। सर्वे अपि प्रयत्नं कुर्वन्तु। एतत् पद्यमपि उपजातिः एव, एतत् पद्यमपि उपजातिः एव। तत्र तादृशं सोपानि सन्ति किल? 4 पादाः पृथक् कुर्वन्तु, तदनन्तरं प्रत्येक अक्षरम् अपि तत्र स्वीकृत्य पृथक् कुर्वन्तु। प्रत्येकस्य अक्षरस्य लक्षणं किं, तत्र किम् अक्षरम् अस्ति, गुरुः अस्ति वा लघुः अस्ति वा, तदपि पश्यतु। तदनन्तरं गणः, कीदृशः गणः तत्र भवन्ति, 3 अक्षराणि स्वीकृत्य कस्मिन् गणे अस्ति इति पश्यन्तु। तदनन्तरं तत्र कीदृशं लक्षणमस्ति, इन्द्रवज्र वृत्तस्य लक्षणमस्ति वा, उपेन्द्रवज्र वृत्तस्य लक्षणमस्ति वा, अस्ति चेत् कस्मिन् पादे अस्ति इन्द्रवज्र, कस्मिन् पादे उपेन्द्रवज्र अस्ति, एतादृशं लिखन्तु। उपजातिः इत्युक्ते वृत्तम्, इन्द्रवज्रवृत्तं कुत्र भवति, उपेन्द्रवज्रवृत्तं कुत्र भवति इति लिखन्तु। अभ्यासरूपेण कुर्वन्तु। अस्तु, इदानीं वसन्ततिलक। वसन्ततिलक इत्यपि एकं वृत्तम् अस्ति। तस्य लक्षणं किम्? उक्ता वसन्ततिलका तभजा जगौ गः। अत्र वयं लक्षणम् एव स्वीकृत्य अक्षराणि पृथक् कुर्मः चेत् तत्र उ इति गुरु, उ अनन्तरं संयुक्तवर्णः अस्ति इति कारणेन उ गुरु भवति। ता अपि गुरु एव, व लघु, स गुरु। किमर्थं? तत्र संयुक्तवर्णः अस्ति, अतः स गुरु। न्त लघु, ति अपि लघु, ल अपि लघु, का दीर्घः अस्ति अतः गुरु, त ह्रस्वः अतः लघु, भ तदपि ह्रस्वः अतः लघु, जा दीर्घः अस्ति अतः गुरु, ज लघु ह्रस्वः, गौ गुरु, गः अपि गुरु। एतदेव
लक्षणं वसन्ततिलकायाः। तत्र त्रीणि अक्षराणि स्वीकृत्य कस्मिन् गणे अस्ति इति द्रष्टव्यम्। अत्र गुरु गुरु लघु इति अस्ति। गुरु गुरु लघु तागणः, तदनन्तरं गुरु लघु लघु, गुरु लघु लघु भागणः, तदनन्तरं लघु गुरु लघु, लघु गुरु लघु जागणः, पुनः लघु गुरु लघु, अतः पुनः जागण एव भवति, तदनन्तरं गुरुद्वयम् अन्ते। अत्र पश्यतु, उक्ता वसन्ततिलका तभजा, अतः तभज जघौ, अत्र अक्षरद्वयमस्ति, अतः द्विवचने अस्ति। ज इति एकम् अक्षरं, ग इति एकम् अक्षरम्, अतः जगौ। अत्र जागणः अस्ति, तदनन्तरं ग गुरु इति सूचयति, गः अपि गुरु एव सूचयति, अतः गुरुद्वयम्। तभज जघौ इत्युक्ते जागण गुरु, तदनन्तरं गः इत्युक्ते अपि गुरु एव। एतदेव वसन्ततिलकायाः लक्षणम्। मातः समस्त जगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रुतवचनप्रिय दानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम्। सुप्रभातं, वेङ्कटेश सुप्रभातस्य वृत्तं वसन्ततिलका। मातः समस्त जगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रुतजनप्रिय दानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम्। अत्र वयं पश्यामः चेत् प्रत्येकस्मिन् पादे आदौ कति अक्षराणि सन्ति इति द्रष्टव्यम्। वसन्ततिलके क्षम्यताम्, 14 अक्षराणि भवन्ति वसन्ततिलके। उपेन्द्रवज्रायाम् इन्द्रवज्रायाम् 11 अक्षराणि भवन्ति। तादृशं वसन्ततिलके कति अक्षराणि भवन्ति? तत्र 14 अक्षराणि भवन्ति। प्रत्येकस्मिन् पादे 14 अक्षराणि भवन्ति। आदौ किं करणीयम्? आदौ पृथक् कुर्वन्तु अक्षराणि, एकमेकम् अक्षरम् अनन्तरं पृथक् कृत्वा तत्र 14 अक्षराणि सन्ति वा प्रति एकस्मिन् पादे इति पश्यन्तु। तदनन्तरम् एतत् अक्षरं कीदृशम् अक्षरं, लघु वा गुरु अक्षरं वा इत्यपि पश्यन्तु। अहं केवलं प्रथमपादं द्वितीयपादमेव स्वीकृतवती। भवतः सर्वे अनन्तरं तृतीयपादे चतुर्थपादे किम् अस्ति इति पश्यन्तु, अभ्यासरूपेण कुर्वन्तु। आदौ अक्षराणां पृथक् करणीयं, तदनन्तरं कीदृशम् अक्षरमस्ति, लघु अक्षरं वा गुरु अक्षरं वा, तदनन्तरं 3 अक्षराणि स्वीकृत्य पृथक् कुर्वन्तु। 3 अक्षराणि स्वीकृत्य गणः, कः गणः इति पश्यन्तु। तदनन्तरं सर्वं मिलित्वा तत्र गणः, तागणः, भागणः, जगणः गुरुद्वयमस्ति चेत् वसन्ततिलकायाः लक्षणम् एतदेव। तादृशं तत्र अस्ति वा इति पश्यन्तु। तत्र पश्यामः चेत् मा गुरु दीर्घ अक्षरम् इति कारणेन गुरु एव। त
तापि गुरु किमर्थं तत्र संयुक्ताक्षरम् अस्ति अनन्तरम् अतः गुरु स ह्रस्वः अतः लघु म गुरु अनन्तरं संयुक्ताक्षरम् अस्ति इति कारणेन म गुरु स्त लघु ह्रस्वः अतः लघु जा अपि ह्रस्वः लघु गा अपि ह्रस्वः लघु तां तत्र अनुस्वारः अस्ति अतः गुरु म लघु ह्रस्वः अतः लघु दु अपि ह्रस्वः अतः लघु कै दीर्घः अतः गुरु ट ह्रस्वः लघु भा दीर्घः अतः गुरु रेः तत्र रे इत्यपि दीर्घः एव विसर्गः अपि अस्ति अतः गुरु एव एतादृशमेव द्वितीयपादे अपि सन्ति अक्षराणि वयं पृथक् कृत्वा पश्यामः चेत् एतादृशमेव वा अपि गुरु क्षो क्षो अपि गुरु वि लघु हा गुरु रि नि म त्रयः अपि लघु एव नो गुरु हार लघु दि गुरु व्या लघु मूर्ते द्वयमपि गुरु अत्र वयं पश्यामः चेत् आदौ किम् अस्ति कः गणः अस्ति इति पश्यामः चेत् गुरु गुरु लघु तत्र गुरु गुरु लघु गण तादृशम् अनन्तरं लघु गुरु गुरु लघु गुरु गुरु क्षम्यतां गुरु लघु लघु गुरु लघु लघु वयं पश्यामः चेत् भागण भा एव अस्ति पुनः तत्र किम् अस्ति पश्यामः चेत् लघु गुरु लघु तादृशमेव अनन्तरमपि लघु गुरु लघु अतः द्वयमपि जगणः एव अनन्तरं गुरुद्वयम् अस्ति अतः वसन्ततिलका एतत् वृत्तं वसन्ततिलका वृत्तम् अतः अक्षराणि दृष्ट्वा अस्माभिः आदौ निर्माणं कर्तव्यम् अत्र 11 अक्षराणि सन्ति चेत् त्रिष्टुप् जातिः भवति अतः त्रिष्टुप् जातिः इत्युक्ते केवलम् एकं वृत्तं न तत्र इन्द्रवज्र अपि अस्ति उपेन्द्रवज्र अपि अस्ति उपजातिः अपि अस्ति किन्तु 14 अक्षराणि सन्ति चेत् वसन्ततिलका अतः वसन्ततिलका इत्युक्ते तत्र तस्य लक्षणं किम् इति वयं जानीमः एव तादृशम् अस्ति वा इति पश्यन्तु एतदपि एकं पद्यम् अस्ति रघुवंशे वसन्ततिलका एव तस्य वृत्तस्य नाम अभ्यासरूपेण कुर्वन्तु अनन्तरं पश्यतु किं किम् अस्ति कीदृशवर्णाः अक्षराणि सन्ति तत्र कीदृशी अक्षराणि तदनन्तरं गणः के गणाः सन्ति तदनन्तरं वसन्ततिलकायाः लक्षणमस्ति वा इति पश्यन्तु रघुवंशे सर्वे श्लोकाः वसन्ततिलकायामेव अस्ति अतः किमपि श्लोकमिति न पद्यं किमपि पद्यं स्वीकुर्वन्तु स्वीकृत्य पश्यन्तु वसन्ततिलकायाः लक्षणमस्ति वा इति पश्यन्तु तदनन्तरम् अनुष्टुप् अनुष्टुप् वयं सर्वे जानीमः एव 4 पादाः भवन्ति आदौ पद्यमिति कारणेन प्रत्येकस्मिन् पादे 8 अक्षराणि अपि भवन्ति पादे 8 अक्षरयुक्तानि सर्वाणि वृत्तानि अनुष्टुप् इति कथ्यन्ते यथा 11 वर्णाः सन्ति चेत् त्रिष्टुप् इति वयं वदामः तादृशमेव अत्र अनुष्टुप् इत्युक्ते 8 अक्षराणि भवन्ति प्रत्येकस्मिन् पादे त्रिष्टुप् इत्युक्ते 11 अक्षराणि अनुष्टुप् इत्युक्ते 8 अक्षराणि भवन्ति तत्रापि भेदाः सन्ति
कति भेदाः प्रभेदाः सन्ति? 200 ऊर्ध्व 50 प्रभेदाः सन्ति। 256 types. 200 ऊर्ध्वं 50 प्रभेदाः। त्रिष्टुप् तत्रापि वयं दृष्टवन्तः प्रभेदाः सन्ति। तत्रापि त्रिष्टुप् इत्युक्ते तत्र उपेन्द्रवज्र इति एकः प्रभेदः अस्ति, इन्द्रवज्र इति एकः प्रभेदः अस्ति, उपजातिः इति एकः प्रभेदः अस्ति। तादृशम् अनुष्टुप् वृत्तम् इत्युक्ते अनुष्टुप् जातिः इत्युक्ते तत्रापि एकः प्रभेदः, प्रसिद्धः प्रभेदः अस्ति, श्लोकः इति। श्लोकः इति वृत्तस्य लक्षणं किम्? पंचमं लघु सर्वत्र, सप्तमं द्विचतुर्थयोः, गुरुषष्ठं च पादानां चतुर्णां स्यादनुष्टुभिः। अत्र एतत् श्लोकमेव स्वीकृत्य वयं पृथक् कुर्मः चेत् तत्र कीदृशं लक्षणम् अस्ति इति वयं ज्ञातुं शक्नुमः। अत्र किम् अस्ति? पंचमं लघु सर्वत्र इत्युक्ते सर्वत्र इत्युक्ते चत्वारः पादेषु, चतुर्षु पादेषु अपि किं भवति? पंचमं लघु अक्षरं भवति। किम् अक्षरं लघु अक्षरं भवति इति पश्यामः चेत् पंचम अक्षरम्। आदौ प्रथमपादः इत्युक्ते पंचमं लघु सर्वत्र। तत्र पश्यन्तु 1 2 3 4 5। अत्र गु इति पंचम अक्षरं लघु भवति। अत्र सर्वत्र इति अस्ति, अतः चतुर्षु पादेषु अपि अस्माभिः द्रष्टव्यं तत्र पंचम अक्षरं लघु वा इति। द्वितीयपादे पश्यतु 1 2 3 4 5 च अपि पंचमाक्षरं द्वितीयपादे लघु एव। तृतीयपादे 1 2 3 4 5 च अपि लघु एव। चतुर्थपादे 1 2 3 4 5 द अपि लघु एव। अतः चतुर्षु पादेषु अपि पंचमाक्षरं लघु। सप्तमं द्विचतुर्थयोः। सप्तम अक्षरं केवलं द्वितीयपादे चतुर्थपादे लघु भवति। द्वितीयपादे सप्तमाक्षरम् इत्युक्ते ऋत अपि लघु एव। तदनन्तरं चतुर्थपादे सप्तमाक्षरम् इत्युक्ते ष्टु, तदपि लघु एव। अतः पंचमं लघु सर्वत्र इत्युक्ते पंचमं लघु सर्वेषु पादेषु, सप्तमं द्विचतुर्थयोः इत्युक्ते सप्तमाक्षरं लघु अक्षरं भवति केवलं द्वितीयपादे चतुर्थपादे। गुरुषष्ठं च पादानां चतुर्णां। षष्ठम अक्षरं गुरु भवति सर्वेषु पादेषु, पादानां चतुर्णामपि सर्वेषु चतुर्षु पादेषु अपि गुरु अक्षरं भवति षष्ठमाक्षरम्। षष्ठमाक्षरम् इत्युक्ते किं? प्रथमपादे स गुरु अक्षरम् एव। किमर्थम्? अनन्तरं संयुक्तवर्णः अस्ति, अतः स गुरु। द्वितीयपादे तु अपि गुरु एव। अनन्तरं किम् अस्ति? संयुक्ताक्षरम् अस्ति ऋत इति, अतः गुरु। तृतीयपादे पा दीर्घः, अतः गुरु एव। चतुर्थपादे नु, अनन्तरं संयुक्ताक्षरम् अस्ति इति कारणेन गुरु अक्षरमेव। अतः गुरुषष्ठं च पादानां चतुर्णाम् इत्युक्ते चतुर्षु पादेषु अपि षष्ठम अक्षरं गुरु। एतादृशं लक्षणम् अस्ति चेत् स्यात् अनुष्टुभिः। इट् केन् बि अनुष्टुप् छन्दः।
अनुष्टुप् जातिः इति अर्थः। अतः सर्वेषु पादेषु पञ्चमाक्षरं लघु भवति, सर्वेषु पादेषु षष्ठमाक्षरं गुरु भवति, केवलं द्वितीयपादे चतुर्थपादे सप्तमाक्षरं लघु भवति। एतादृशं लक्षणं दृश्यते चेत् तत्र श्लोकः इति वृत्तस्य लक्षणम् अस्ति। श्लोकः इति वृत्तम् अनुष्टुप् जातिः अनुष्टुप् जात्याः एकं वृत्तम्। अतः अनुष्टुप् इत्युक्ते किं? कः अर्थः इत्युक्ते सर्वेषु पादेषु अष्टाक्षराणि सन्ति चेत् अनुष्टुप् एव। भगवद्गीतायां बहूनि पद्यानि सन्ति, ते सर्वे अनुष्टुप् एव, किन्तु तत्र श्लोकः इति वृत्तस्य लक्षणं सर्वेषु पद्येषु न भवति। अनुष्टुप् एव। Out of 700, 646 verses are anushtup. But all these 646 verses have a shloka vrittam is there in all these anushtup. You have to see. Not every one of the 646 verses have the shloka feature. So shlokasya vrittasya lakshanam सर्वेषु भगवद्गीतायां श्लोकेषु नास्ति। नाट् श्लोकेषु, पदेषु नास्ति। पदेषु नास्ति एव। किमर्थं चेत् अनुष्टुप् अस्ति। अनुष्टुप् इति जातिः। यथा त्रिष्टुप् इति एका जातिः, अनुष्टुप् अपि एका जातिः एव। जातिः इत्युक्ते तत्र अनुष्टुप् इत्युक्ते किम्? अष्ट अक्षराणि प्रत्येकस्मिन् पादे अस्ति वा? प्रत्येकस्मिन् पादे अष्ट अक्षराणि भवन्ति अनुष्टुप् जात्यां, किन्तु तत्र प्रभेदः अपि भवति। प्रभेदः इत्युक्ते सब कैटेगरी। लाइक इन त्रिष्टुप् वी हैव सब कैटेगरीज। वृत्ताः सन्ति, वृत्तानि सन्ति, इन्द्रवज्र, उपेन्द्रवज्र, उपजातिः इति। दे ऑल बिलोंग टू त्रिष्टुप् कैटेगरी. All have 11 syllables, but it's a different vrittam because each of one have different gana. There is a difference in the gana, right? Same way in Anushtup also, if there is 8 syllables in all the padas, it is Anushtup only. It belongs to Anushtup jati eva. But the subcategories are there. Many subcategories are there. Vipula iti asti. तादृशं श्लोकः इति अपि अस्ति. बट श्लोकः इस् अ प्रसिद्धः वृत्तम्. सो श्लोकस्य लक्षणं किम् इत्युक्ते एतदेव श्लोकस्य लक्षणम्. एतादृशं सर्वेषु पादेषु दृश्यते चेत् तत् वृत्तं श्लोकवृत्तम्. अनुष्टुप् जातिः श्लोकवृत्तम् इति अर्थः. उदाहरणं पश्यामः. वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. आदौ यतिः कुत्र भवति? यतिः पादस्य अन्ते भवति. अतः वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. यतिः प्रत्येकस्मिन् पादस्य अन्ते भवति. 4 पादाः सन्ति. प्रत्येकस्मिन् पादे 8 अक्षराणि अपि सन्ति. किन्तु श्लोकस्य लक्षणमस्ति वा इति पश्यामः चेत् अत्र पञ्चमाक्षरं लघु सर्वेषु पादेषु अस्ति. तदनन्तरं द्वितीय-चतुर्थपादे एव लघु अक्षरं भवति. सप्तमाक्षरं लघु अक्षरं भवति, तदपि अस्ति. तदनन्तरं गुरु सर्वेषु पादेषु भवति. षष्ठमाक्षरं सर्वेषु पादेषु गुरु अक्षरम् एव. तादृशम् अस्ति वा? तादृशमपि अस्ति. पश्यतु. मा ह्रस्वः अतः लघुः, हा गुरुः, तदनन्तरं सा अपि लघु, मा गुरुः,
संयुक्ताक्षरम् अस्ति इति कारणेन मा गुरु प्रलघु रु गुरु ने क्षम्यतां रु लघु ने गुरु शु लघु सापि गुरु एव तत्र संयुक्ताक्षरम् अस्ति इति कारणेन तदनन्तरं निर्व लघु एतत् श्लोकवृत्तस्य लक्षणमेव अतः श्लोकः एव वक्रतुण्ड महाकाय that's why we call shloka it's because of the shloka meter like for Gayatri mantram we say Gayatri because of the name Gayatri Chandas iti tasya nama Gayatri Chandah iti tasya nama atah Gayatri iti Gayatri mantram like that if we say Vakratunda Mahakaya Saraswati Namastubhyam सर्वे तत्र किम् अस्ति तत्र श्लोकः इति वृत्तम् अस्ति अतः एव श्लोकः इति वयं वदामः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् आदित्यहृदयं तत्रापि वयं पश्यामः चेत् अनुष्टुप् छन्दः अस्ति तदनन्तरं श्लोकवृत्तस्य लक्षणम् अस्ति वा इत्यपि पश्यामः चेत् अस्ति एव अतः एव आदित्यहृदयमपि श्लोकः इति उच्यन्ते so we can't say everything as shloka because shloka that is called shloka because of the meter shloka meter only so we have to be very careful in Bhagavad Gita also we call everything as shloka because most of the Bhagavad Gita are in shloka meter out of 646 verses most of them are of shloka meter only that's why we call Bhagavad Gita also as shloka श्री राम राम रामेति विष्णु सहस्रनामे अस्ति तदपि वयं पश्यामः चेत् श्लोकस्य वृत्तस्य लक्षणं तत्र भवति सर्वमङ्गलमाङ्गल्ये एतद् दुर्गा श्लोकमेव तत्रापि वयं पश्यामः चेत् तत्र श्लोकस्य वृत्तस्य लक्षणम् अस्ति गृहपाठरूपेण कुर्वन्तु तत्र श्रीराम रामेति अत्र चत्वारः पादाः भवन्ति पृथक् कुर्वन्तु तदनन्तरं अक्षरम् एकमेकम् अक्षरं स्वीकृत्य गुरु लघु वा इति पश्यन्तु किन्तु तत्र सुलभतया वयं ज्ञातुं शक्नुमः किमर्थं चेत् श्लोकस्य वृत्तस्य लक्षणं केवलं वयं पञ्चम अक्षरं सर्वेषु पादेषु लघु वा इति द्रष्टव्यं तावदेव प्रति अक्षरं स्वीकृत्य कर्तुं न आवश्यकं तत्र अस्ति केवलं पञ्चम अक्षरं लघु वा सर्वेषु पादेषु केवलं षष्ठम अक्षरं गुरु वा सर्वेषु पादेषु तदनन्तरं केवलं द्वितीयपादे चतुर्थपादे लघु अक्षरं सप्तम अक्षरम् अस्ति वा इत्येव द्रष्टव्यम् in rest of the vrittas if you see in Upendra Vajra Indra Vajra or any other vrittam if you see Vasanta Tilaka in all those things we have to find out each aksharam whether it is laghu or guru because their gana we have to classify it as gana but in shloka vrittam we have to just figure out only the fifth sixth of all the padas aksharam whether it is laghu is there in the fifth syllable sixth one is guru syllable then for the seventh one only for the second and fourth pada you have to see whether it is a laghu syllable that's all you don't have to find out for each aksharam whether it is laghu guru laghu because there is no gana classification here so that is why this meter is very very famous it is the easiest meter that is why it is applied in pretty much all the padyams that's why this shloka meter is very very famous most of the shlokas we knew whether it be
Karagre Vasate Lakshmihi, the shloka which we recite as soon as we get up, or uh, the other one, before we place our feet on the ground, we say, what is that shlokam? I forgot. My God. Okay. Then we have this Gange cha Yamune chaiva. Before, while we take bath, we recite that shlokam. That is also if you see shloka meter only. Then when we Annapurne Sadapurne, we recite the shloka before we eat. That also if you see it is in shloka meter. Like that, the most of the shlokas which we know, like Guru Brahma, Guru Vishnu, or Saraswati Namastupyam, or Vakratunda Mahakaya, all these shlokas, even Enakshara Mamnaya, Maheshwara, Adhigamya Maheshwarat, all these shlokas which we know, most of the shlokas that we know are called shloka because of the shloka meter. And shloka meter is a very, very simple meter. That's why you can see it has been applied in most of the shlokas we know. Yeah. So I think that's all with respect to the chandas. Chandah. Sarva Vrittam. It's better if we say it Vrittam because we are dealing only with the Vrittam here. Chandaha, if we say it is a broad name. Anushtup Chandaha, if we say it is in Vaidika, but if we say in Laukika, in Anushtup Chandaha, we have lot of different Vrittams, and one of the famous Vrittam is Shloka. So generally we refer to Laukika Chandas as Vrittam. So to avoid the confusion, we can say it as Vrittam only. Because as I said before, Anushtup Chandaha, it is like a Jati. Anushtup Chandaha is a Jati, Jagati is a Jati, Trishtup is a Jati. Then we have further classifications as Vrittam. So yes, and I found this book to be very useful. The link is here. So you can also go to this website and see. One good thing about this book is at the end of each chapter in Bhagavad Gita, at the end of each chapter, Swami Ram Sukadas ji has mentioned what chandas is used in each chapter. So there you can see where the shloka meter is applied, in which verses you will find the shloka meter. So he would have mentioned Paktya Vaktram. Pakta Vaktram ityukte, it refers to shloka meter. So if it is not mentioned as Pakta Vaktram, then it means it is some other Anushtup Chandaha. It's some other Vrittam in Anushtup Chandaha, which might be a Ra Vipula or Ma Vipula or Na Vipula. So he would have mentioned that in this book. So you can verify. You will know what chandas are used in each Gita shloka in each chapter. Then there is one more website called sanskritSahitya.org. There, please don't go for the translation which is given there, because I felt like some of the translations were not exactly right. So, but the advantage of this website is, one minute, I'll just show you the website. The advantage of the website is it has lot of books, like it has Raghuvamsha, then they have Kiratarjuniyam, Kumara Sambhavam, Naishadiya Charitam. So all these books are there. Then the main advantage you have here is Vadaranatham in Srimad Bhagavad Gita. If you see,
Pratamodhyaya. If we go there, for example, if we take this first shlokam itself, as I said before, please don't go for the translation. The translation is really good in Ram Sukadas ji book. That book is really good. Please see the translation, and also at the end of each chapter the Chandas is mentioned. You can refer for the translation that book. This site is good for Chandas. In this, for each shloka, they are mentioning the Chandas. So here Anushtup Chandas. As I said before, we have to verify whether the shloka vritam is here. It can be Anushtup Chandas because you are going to find 8 aksharas in each pada. But does it have the feature of the shloka? You have to verify. So you can take any shloka and see for yourself whether the shloka meter is there. For example, this first shloka, it's Anushtup Chandaha, okay. But what about the shloka meter? Shloka meter is there, we have to verify. So if you see in this, all the stula aksharam or guru, sarve stula aksharani guru, sarvani stula aksharani guruhu, atra stula aksharam nasti chet lagu, lagu aksharam iti avagantavya. अत्र पञ्चमाक्षरं प्रत्येकस्मिन् पादे पञ्चमाक्षरं लघु वा इति पश्यतु पञ्चमाक्षरं प्रत्येकस्मिन् पादे लघु एव तदनन्तरं षष्ठमाक्षरं गुरु अक्षरं वा प्रत्येकस्मिन् पादे पश्यन्तु प्रत्येकस्मिन् पादे षड अक्षरं षष्ठमाक्षरं गुरुः एव सप्तमाक्षरं द्वितीयपादे चतुर्थपादे लघु अक्षरं वा पश्यामः चेत् लघु अक्षरम् एव द्वितीयपादे चतुर्थपादे सप्तमाक्षरम् अतः श्लोकस्य लक्षणं श्लोकवृत्तस्य लक्षणम् अस्ति इति कारणेन एतत् पद्यं श्लोकः एव एतत् वृत्तं श्लोकः एव तादृशं पश्यन्तु अनुष्टुप् अस्ति किन्तु श्लोकवृत्तस्य लक्षणम् अस्ति वा इति गत्वा पश्यन्तु I think 15.5 is Indrajati or Indravajra or Upendra Vajra something is like that ekanimisha pashyamah so Srimad Bhagavad Gita I think 15th chapter it had some Indra Vajra or Upendra Vajra तत्र गत्वा पश्यन्तु तादृशं तत्र 4 पादाः सन्ति एतत् पद्यम् उपजाति अत्र उपजातिः इत्युक्ते तस्य लक्षणमस्ति वा उपजात्याः लक्षणमस्ति वा इति पश्यन्तु तत्र गुरु अक्षरम् इत्युक्ते स्थूलाक्षरे अस्ति लघु अक्षरम् इत्युक्ते स्थूलाक्षरे नास्ति एतादृशं पश्यन्तु तत्र 15th chapter third is Indravajra तत्र इन्द्रवज्रायाः लक्षणमस्ति वा इति पश्यन्तु एतादृशम् अभ्यासं कुर्वन्तु स्पष्टं भवति इन्द्रवज्र इत्युक्ते किम् उपेन्द्रवज्र इत्युक्ते किं श्लोकः इत्युक्ते किम् एतत् सर्वम् अस्तु तावदेव so this is the last class अस्तु मङ्गलश्लोकम् उक्त्वा समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ